नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्पपापा देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौत्रे महाशक्ति तिमहोदरी महापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्तिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्माता महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्तिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठे भक्तिमानरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालपटे नित्यं महापापविनाशनं त्रिकालः पटे नित्यं धनधान्यसमन्वितः त्रिकाल यः पटे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यम् प्रसन्ना सुभा, इति श्रीलक्ष्मी अष्टकं सम्पूर्णम् नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपाप हरे महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमोस्तु ते िबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौत्रे महाशक्तिमहोदरे महापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्तिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्माता महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते दे। जगस्तिते जगन्माता महालक्ष्मी नमोस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठे भक् मानरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालपटे नित्यं महापापविनाशनं द्विकालः पटे नित्यं धनधान्यसमन्वितः त्रिकालः पटे नित्यम् महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदासुभा इति श्रीलक्ष्मी अष्टकं सम्पूर्णम्